पृथिव्यां तिष्ठन् पृथिव्याः अंतरो यं पृथिवी न वेद यस्य पृथिवी शरीरं यः पृथिवीम् अंतरो यमयत्येषत आत्मा अंतर्याम्यमृतः यः अप्सु तिष्ठन् अभ्यो अंतरो यमापो न वेद यस्यापः शरीरं यः अपान्मन्तरो यमयत्येषत आत्मा अंतर्याम्यमृतः यः अग्नौ तिष्ठन् अग्नेरन्तरो यमग्निर्न वेद यस्याग्निशरीरं यः अग्निम् अंतरो यमयत्येषत आत्मा अंतर्याम्यमृतः यः वायौ तिष्ठन् वायोरन्तरो यं वायुर्न वेद यस्य वायुशरीरं यः वायुम् अंतरो यमयत्येषत आत्मा अंतर्याम्यमृतः यः आकाशे तिष्ठन् आकाशादन्तरो यमाकाशो न वेद यस्याकाशशरीरं यः आकाशादन्तरो यमयत्येषत आत्मा अंतर्याम्यमृतः यः सर्वेषु भूतेषु तिष्ठन् सर्वेभ्यो भूतेभ्यो अंतरो यं सर्वाणि भूतानि न वेद यस्य सर्वाणि भूतानि शरीरं यः सर्वेभ्यो भूतेभ्यो अंतरो